अयि संस्कृतानुरागिणः प्रियाः श्रोतारः नमस्कारः। संस्कृतसाप्ताहिकी इत्येतस्मिन् कार्यक्रमे भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। अहं ऋचा झा कार्यक्रमस्योद्घोषिका उपस्थितास्मि नूतनमङ्कम् आदाय। आगच्छन्तु सर्वप्रथमं शृण्मः दीपक सोलंकी इत्यनेन प्रस्तुतम् अद्यतनं सुभाषितम्। यथा चित्तं तथा वाचो, यथा वाचस्तथा क्रिया, चित्ते वाची क्रियायाञ्च साधुनामेक रूपता। अर्थात सज्जन व्यक्ति वही बोलते हैं जो उनके मन में होता है, और जो उनके मन में होता है वही उनकी क्रिया में भी होता है। अर्थात ऐसे सज्जन व्यक्ति के मन, वचन एवं क्रिया में एक रूपता होती है। अहो सुन्दरम्। प्रिय मित्राणि, अग्रे सरामः सम्प्रति प्रसंग प्रभागं प्रति, यत्र सुमधुरस्वरेण गायति अस्मदीयः सहयोगी जतिन शर्मा। प्रचण्डं प्रकृष्टं प्रगल्भं परेशम् अखण्डम् अजं भानुकोटिप्रकाशम् त्रयः शूलनिर्मूलनं शूलपाणिम् भजेऽहं भवानीपतिं भावगम्यं कलातीतकल्याण कल्पान्तकारी सदा सज्जनानन्ददाता पुरारी चिदानंद संदोह मोहापहारी प्रसीद प्रसीद प्रभो मन्मथारी न यावत् उमानाथ पादारविन्दम् भजन्ति हलोके परे वानराणाम् न तावत् सुखं शान्ति संतापनाशम् प्रसीद प्रभो सर्वभूताधिवासम् प्रसीद प्रभो सर्वभूताधिवासम्। कर्णप्रियावाणी। अयि सम्मान्याः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विक वृत्तान्तः। साम्प्रतं साप्ताहिकी वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी मुदिता वेतालः। संसदः एषमः प्रावृट्टसत्रं पूर्णताङ्गतम्। अस्मिन् सत्रे 14 विधेयकानि प्रस्तुतानि, 12 विधेयकानि पारितानि। भारतीय अंतरिक्ष अनुसंधान संगठनम् इसरो इत्यस्य अध्यक्षः वी नारायणनः अवोचत् यत् भारतस्य प्रथम मानव अंतरिक्ष अभियानस्य गगनयानस्य प्रथमं परीक्षण प्रक्षेपणम् अस्मिन् वर्षे डिसेम्बर मासे भविष्यति। राजधान्यां नवदिल्ल्यां तेनोक्तं यत् गगन अभियानं समुचित प्रगतौ वर्तते। जम्मूकश्मीरे 3 दिवसीयः प्रथमः खेलो इंडिया जल क्रीडा महोत्सवः गुरुवासरात् शनिवासरं यावत् आयोजितः। एतत् आयोजनं जम्मूकश्मीरस्य संस्कृतेः परिस्थितेः च उत्सवरूपेण दृष्टम्। आयोजने 500 क्रीडकैः प्रतिभागिता कृता। बीसीसीआई इत्यनेन 20-20 एशिया कप क्रिकेट स्पर्धायै अथ च महिलानां विश्व चषक क्रिकेट स्पर्धायै भारतीय क्रिकेट दलयोः घोषणा कृता। धन्यवादः। अयि श्रोतारः, साप्ताहिकी वार्तानन्तरं पुनः उपस्थिताहं ज्ञानविज्ञान प्रभागान्तर्गतम् एकं साक्षात्कारम् आदाय अस्माभिः साकं संवादाय उपस्थितो अस्ति अस्माकं सहयोगिन्या निधि झा इत्यनया सह लोकसभा सांसदः प्रतापचन्द्र षडङ्गीवर्यः। सुहृदः विदितचरमेव हि भवतां सतां हि सङ्गः सकलं प्रसूते। अतः आगच्छन्तु ज्ञानविज्ञान निदर्शन्यां प्रभागे। अत्र महाजनानां प्रत्यक्ष वचनम् अवधारयामः।
अद्यास्माकं सन्निधौ विद्यन्ते सात्विकतायाः सरलतायाः प्रतिमूर्तिः मनस्वी तेजस्वी ओजस्वी वर्चस्वी च लोकसभायाः लोकप्रियः सांसदः श्री प्रतापचन्द्रः षडङ्गी। एते अहर्निशं सुरभारतीं सेवमानाः विद्यन्ते। महोदयाः, भवताम् आकाशवाण्याः संस्कृतसाप्ताहिक्याः प्रभागे इयमहं निधिझाः स्वागतं व्याहरामि। नमस्कारः। अत्र तावत् प्रथमः प्रश्नः, लोकसभायां प्रजासंसदि संस्कृतसम्भाषणं कारं को अनुभवः भवतां मनसि प्रफुल्लितः? अन्य गौरवान्वित सांसद्भिः का प्रतिक्रिया च प्रदत्ता? वास्तविकतया लोकसभायां यदा केन्द्रीय संस्कृत विश्वविद्यालय विषये चर्चा अभवत् तस्मिन् समये अहं संस्कृतभाषया वक्तव्यं दत्तवान्। यदा कुत्रापि संस्कृत विषयक चर्चा भवति, कोऽपि विद्यालये भवतु अथवा महाविद्यालये विश्वविद्यालये अथवा जनसभायाम् अहं संस्कृतेन वक्तुं प्रयासं करोमि। किमर्थम्? आङ्ग्लभाषा विषयक चर्चा आङ्ग्लभाषा माध्यमेन भवति, अतः संस्कृतभाषा विषयक चर्चा किमर्थं संस्कृतभाषया न भवति? अतः संस्कृत विश्वविद्यालय विषये अहं संस्कृतेन कथितवान्। वास्तविकतया संस्कृतभाषा केवल एक भाषा न भवति, एक महाशक्ति, अस्माकं राष्ट्रस्य आत्मा वयं कथितुं पारयामः। यदा संस्कृतेन अहं वदामि मम मनसि आत्मविश्वासवर्धनं भवति। पुनः मम अन्य एकः आग्रहः अस्ति। भारतवर्षे अहं दृष्टवान् कतिचित् अध्यापकाः विद्वांसः अपि संस्कृतेन सर्वोच्च उपाधि प्राप्य संस्कृतेन न वदन्ति। संस्कृतसभायां ते आङ्ग्लभाषया अथवा हिन्दीभाषया उडिया भाषया वदन्ति। ते कथयन्ति भवन्तः सर्वे संस्कृतं सम्यक् रूपेण बोधितुं न पारयन्ति, अतः अहम् उडिया भाषया कथयामि। ते कदाचित् न कथयन्ति अनभ्यासात् अहं संस्कृतभाषया घण्टाद्वयं निरर्गलं वक्तुं न पारयामि। ते कथयन्ति भवन्तः सर्वे मूर्खाः, भवन्तः कृते दयां कृत्वा अहं भिन्नभाषया कथयामि। परन्तु जनः चिन्तयति यदि प्रताप षडङ्गी वत् मूर्खः अपि संस्कृतविषये कोऽपि उपाधिः नास्ति तथापि संस्कृतेन वक्तुं पारयति, तर्हि संस्कृत एक कथनयोग्य भाषा। अन्यथा तेषां मनसि विचारमस्ति संस्कृत एक वन्दनीय भाषा, पूजनीय भाषा, देववाणी, परन्तु कथितभाषा न भवितुं पारयति। अतः जनानामपि आत्मविश्वासवर्धनं भविष्यति, ते अपि संस्कृतेन वक्तुम् आग्रही भविष्यति। तदर्थम् अहं संस्कृतभाषया कथयामि। यदा संस्कृतेन वदामि मम मनसि आनन्दः आगच्छति। संस्कृततः आनन्दसागरः भवति। पुनः कतिपय सांसदाः अपि आगत्य मत्कृते अभिनन्दनमपि दत्तवन्तः। संस्कृतो भारते गौरवस्य विषयः भवति इति स्वामी विवेकानन्दः कथयति। परन्तु अहं न तु संस्कृते विद्वान्, न तु संस्कृते निरर्गलं कथनार्थं मम पार्श्वे सुयोगमस्ति। अतः अहं संस्कृत विद्वांसः न भवामि, परन्तु संस्कृतप्रति मम मनसि आन्तरिकश्रद्धा अस्ति। धन्यं भारतवर्षम्। भवतां दृष्ट्या राष्ट्रनिर्माणे गीर्वाण्याः किं योगदानम्? किमेषा केवलं प्राचीनभाषा अथवा भविष्यस्य पथप्रदर्शिका? संस्कृतभाषा वास्तविकतया एकं महाचेतनायाः आधारः भवति। अस्माकं राष्ट्र इत्युक्ते किम्? आधुनिकराजनीतिविज्ञानविशारदाः कथयन्ति राष्ट्रस्य चतुर्विध घटकाः सन्ति। एक भूखण्ड अर्थात् टेरिटरी, जनसमष्टि पॉपुलेशन, सर्वकार गवर्नमेंट, सार्वभौमत्वम् अर्थात् सॉवरेनिटी। परन्तु सामान्य चिन्तनया एतस्य तर्कस्य असारता सिद्धा भवति। किं मोगल अफगान इंग्रेज शासन समये अस्माकं राष्ट्रं न अभवत् वा? अस्माकं राष्ट्र अत्यन्त प्राचीन, सर्वाधिक प्राचीनः अस्ति। वेदाः कथयन्ति वयं राष्ट्रबलो मोजश्च जातम्। अस्माकं शास्त्र वदति वयं राष्ट्रे जागृयाम पुरोहितः। अस्माकं राष्ट्र सृष्टिवत् प्राचीनः भवति। यदा समग्रे विश्वे कुत्रापि सभ्यतायाः उन्मेषः न अभवत्, यूरोप अमेरिका देशे जनाः कदाचित् खाद्याभावेन नरमांसापि भोजनं कृतवन्तः। अरण्यमध्ये नीलरङ्गेन शरीरं रञ्जयित्वा लग्नं भूत्वा ते भ्रमणं कृतवन्तः। तस्मिन् समये अपि अस्माकं देशे एक अत्यन्त चमत्कार सभ्यता सम्पन्न एक महान् संस्कृतेः आविर्भावः अभवत्। अस्माकं पूर्वजाः कृणन्तो विश्वमार्यम् अर्थात् समग्रे विश्वे ज्ञानालोक वितरणं करिष्यामः इति सगर्वेण उक्तवन्तः। वयं तेषां उत्तरदायिनः। कला साहित्य विज्ञान दर्शन खगोल विद्या ज्योतिर्विद्या चिकित्सा विद्या युद्धशास्त्र अर्थनीति अध्यात्मनीति समस्त ज्ञानानां भण्डार अस्माकं संस्कृत वाङ्मये अस्ति। अतः सर्वाधिक प्राचीन राष्ट्र सर्वाधिक गौरवपूर्ण राष्ट्रस्य उत्तराधिकारी रूपेण अस्माकं भारतवर्षस्य सर्वे नागरिकाः स्पर्धिता भवन्तु। भारतस्य प्राण किम्? भारतस्य प्राण भवति अस्माकं संस्कृति। अस्माकं संस्कृति संस्कृताश्रयी।
वेदोपनिषदि सकल ग्रन्थाः पुराणादि समस्त वाङ्मय संस्कृतेन रचितवन्तः अस्माकं पूर्वजाः। अतः संस्कृतं विना भारतस्य कल्पना वयं कर्तुं न पारयामः। परन्तु यदि सामान्य चिन्तां करिष्यामः वयं जानीमः कि सर्वकार राष्ट्रनिमित्तम् आवश्यकं, परन्तु राष्ट्रगठननिमित्तम् अपरिहार्यं न भवति। अस्माकं यदा वयं वैदेशिक शासनाधीन आसम् तस्मिन् समये अपि एक राष्ट्ररूपेण वयं स्थितवन्तः। अस्माकं राष्ट्रस्य आधार किम्? एक भूखण्ड, एक जनसमष्टि। भूखण्डेन सह जनानां सम्पर्क तद् भवति अस्माकं संस्कृतिः। अतिप्राचीनकालात् अस्माकं भारतमातुः सह सम्पर्कः निर्धारितमस्ति। तद् भवति माता भूमिः पुत्रं प्रदिव्यः। भगवान् श्रीरामचन्द्रेण उक्तम् अपि स्वर्णमयी लङ्का न मे लक्ष्मण रोचते जननीं जन्मभूमिश्च स्वर्गादपि गरीयसी। भगवत्पाद आद्य शंकराचार्येण उक्तं प्रातः स्मरामि शुभदां वरदां वरेण्यं सिन्धूर्मि धौतचरणं शुधियां शरण्यम्। स्वामी विवेकानंद कथयति भारत माता साक्षात् जीवंत जागृत राष्ट्रदेवता। सा इदानीं पशुबलि न इच्छति, सा नरबलि इच्छति। साक्षात् जीवनदानं कर्तव्यम्। तथैव अस्माकं बंकिमचन्द्र महोदयेन गीतवान् तस्य वन्दे मातरं कवितायां त्वं हि दुर्गा दश प्रहरण धारिणी कमला कमलदल विहारिणी वाणी विद्यादायिनी नमामि त्वां नमामि कमलाम् अमलाम् अतुलां मातरं वन्दे मातरम्। तदेव संस्कृत भाषा न केवल प्राचीन भाषा, आधुनिक युगस्य अपि सन्देशवाहकः। यथा हिमाद्री प्राचीनं भूत्वापि नित्यनवीनं वृद्धा न भवति, तथैव सर्वाधिक प्राचीन भाषा भूत्वापि सा इदानीं हिमाद्रिवत् अनन्ततारुण्यस्य अक्षय तेजसा विद्यमानमस्ति। आगामिनि दिने अपि संस्कृत भाषा समग्र विश्वस्य कल्याण साधनं करिष्यति। संस्कृत भाषा इदानीं अस्माकं इदानीं युग भवति विज्ञान भित्तिक युग। विज्ञानं विना कोऽपि चिन्ता न कर्तुं पारयामः। संस्कृत भाषा सर्वाधिक विज्ञान सम्मता भाषा। लेखनानुसारम् उच्चारणं पुनः संगणक निमित्तं सर्वाधिक योग्य भाषा इति वैज्ञानिकाः प्रमाणितवन्तः। अंतरिक्ष विज्ञाने केवल संस्कृत भाषा अविकल रूपेण संकेत प्रापयति। अन्या भाषा भग्ना भवन्ति, विकृता भवन्ति। अतः समग्र विश्वस्य भविष्यत् भवति संस्कृत भाषा। मानव समाजस्य भविष्यत् संस्कृते निहितम्। अतः अस्माकं IIT, आइजर, नाइजर आदि विज्ञान भित्तिक संस्थाः, विश्वस्तरीय संस्थाः इदानीं विज्ञान भारती सह मिलित्वा संस्कृत विषयक गवेषणाम् आरब्धवन्तः सन्ति। सत्यम्। अस्मिन्नेव क्रमे अयं प्रश्नः, राजनीतिक संसारे व्यस्तः सन् संस्कृताभ्यासाय संस्कृत प्रेमणे वा कथम् इदानीम् आत्मानं व्यापारयन्ति भवन्तः? वस्तुतः राजनीतिक व्यस्तता कारणतः संस्कृत अध्ययन अथवा संस्कृत विषयक चर्चा कर्तुं मम पार्श्वे समयस्य घोर अभावः अस्ति। परन्तु अस्माकं कार्य वयं संस्कृतायन कर्तुं पारयामः। अतः प्रतिदिन शतसहस्र जनानां कृते वयं मिलामः, तेन सह वार्तालापं कुर्मः, तेषां सकल समस्यानां समाधान निमित्तं संस्कृत साहित्य भण्डारतः वयं विविध निर्णयं कुर्मः। तथा अस्माकं रामायणे महाभारते बहुविध मार्गदर्शक प्रसंगाः सन्ति। पुनः संस्कृत संभाषण भवतु अथवा संस्कृत विश्वविद्यालये भवतु, संस्कृत पंडितानां सह चर्चा आलोचना यदा कदा मिलति। अस्माकं व्यस्त जीवन भूत्वापि वयं प्रचेष्टां कुर्मः। पुनः अस्माकं राजनेतारः कृते अहम् अपि कथयामि कि संस्कृत अस्माकं प्रेरणाय उत्सव। अस्माकं भाषणे भवतु, चर्चायां भवतु, जीवने अपि भवतु, वयं संस्कृत वाङ्मयतः बहुविध प्रेरणाप्रद प्रसङ्गं नीत्वा कार्यं कर्तुं पारयामः। एकदा अहं स्मरामि, एकदा वर्षत्रयात् पूर्वम् अस्माकं माननीयवर प्रधानमन्त्री नरेन्द्र मोदी महोदयानां परीक्षा पे चर्चा कार्यक्रमे अहम् उपविष्टवान्। एक विद्यार्थी बालिका पृष्टवती, भो महोदयः, भवान् ईदृशी परिश्रमं कुर्वन्ति, किमर्थं क्लान्तं न भवति? नरेन्द्र मोदी महोदयेन तत्कालम् उत्तरं दत्तवान्, किमर्थम् 135 कोटिसः जनाः मम आत्मनः भवन्ति। अतः तेषां कृते यदा अहं परिश्रमं करोमि, अहं क्लान्तं न भवामि। ते सर्वे मम परिवारः। तथैव वसुधैव कुटुम्बकम् इति भवति अस्माकम् आदर्शः। अस्माकं वैदिक वाङ्मये ते कथयन्ति, ईशावास्यमिदं सर्वं यत्किञ्चं जगत्यां जगत् तेन त्यक्तेन भञ्जिता मा गृदकस्य सुन्दरम्। अर्थात् समग्र विश्वस्य एकत्व, मानवस्य दिव्यता अस्माकं संस्कृत वाङ्मयस्य सिद्धान्तद्वयम्। यदि समग्र विश्व आत्मनः
स्वरूप इति वयं चिन्तयामः तर्हि कार्ये क्लान्तिः न आगमिष्यति। अतः संस्कृतवाङ्मये अस्माकं समग्रमूल्यबोधानां भण्डारः भवति। एक राष्ट्रनिर्माणनिमित्तम् आदर्शनागरिकस्य आवश्यकता भवति। अतः नागरिकाः भवन्ति एकराष्ट्रस्य स्तम्भस्वरूपाः। उत्तमनागरिकनिर्माणं न कृत्वा एक शक्तिसम्पन्नराष्ट्रनिर्माणं भवितुं न पार्यते। संस्कृतवाङ्मये तादृश महत्त्वपूर्णविषयाणां भण्डारं भवति। भवन्तः स्वकीयम् अमूल्यमपि स्वकीयं नैजं समयं कल्पितवन्तः। एतदर्थं धन्यता वचांसि आवश्यक्रियते। नमस्कारः। मन्येऽहं यत् अनेन संवादेन भवन्तः सर्वे निश्चयमेव लाभान्वितं भविष्यन्ति। अस्तु, अधुना कार्यक्रमस्य अग्रे बालवल्लरी प्रभागे बालानां सुखबोधाय आत्मानुरञ्जनाय च पुरुषोत्तम शर्मा प्रस्तौति एकां रुचिकरां कथाम्। बालाः नमो नमः। आगच्छन्तु अद्य परहितं परोपकारः इति कथां शृण्मः। पुरा एकस्मिन् ग्रामे एकः वटवृक्षः आसीत्। तस्य छायायां बहवः पशवः, पक्षिणः, बालकाः च विश्रान्तिं प्राप्नुवन्ति स्म। एकदा ग्रामे कश्चित् धनाढ्यः पुरुषः स्वगृहस्य शोभायै वृक्षं कर्तितुम् अचिन्तयत्। सः काष्ठकारम् आहूतवान्। एषः वृक्षः मम भूमौ वर्तते, अतोऽहम् एनं कर्तुम् इच्छामि। काष्ठकारः शस्त्रं गृहीत्वा वृक्षं छित्तुं प्रवृत्तः। तदा ग्रामस्य बालकाः समागत्य उक्तवन्तः, भवता यदि वृक्षः छिद्यते तर्हि अस्य छायायां वयं क्रीडितुं न शक्नुमः। अनेन वृक्षेण अस्माकं जीवनं सुखमयं भवति। पशवः अपि जलदृष्ट्या वृक्षं रक्षितुम् आगतवन्तः। वटवृक्षः अपि मनसा प्रार्थयत्, हे मानव, मम छायायाः पात्राणां फलानां च लाभेन बहवः जीवाः सुखं लभन्ते। यदि मां छेत्तुम् इच्छसि तर्हि अहं मौनं गमिष्यामि, किन्तु एतेषां सर्वेषां दुःखं कथं सहिष्ये। एतत् श्रुत्वा धनाढ्यः विचारं कृतवान्। सत्यं, वयं लोभात् स्वहितमेव चिन्तयामः, किन्तु परहितं विस्मरामः। ततः सः वृक्षं न छित्त्वा तत्रैव रोपणकार्यं कृत्वा वृक्षस्य रक्षणं कृतवान्। बालकाः हृष्टाः अभवन्, पशवः प्रसन्नाः जाताः, पक्षिणः च कूजनम् आरब्धवन्तः। वृक्षं परिभ्रम्य आनन्दं च सूचितवन्तः। अनया कथया ज्ञायते यत् परहितं परमार्थं मन्यते। यः वृक्षवत् परोपकाराय जीवति सः एव लोके पूज्यते। धन्यवादाः। ज्ञानवर्धिनी एषा कथा। प्रियाः श्रोतृवृन्दाः, अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतमिति, यस्मिन् प्रभागे अस्माकं सहयोगी ललितमोहन तिवारी इत्यनेन प्रस्तूयते ऐक्यभावयुतासु भाषासु नानाविधवाक्यानि। प्रथमं वाक्यम् अस्ति, भारतस्य तृतीयः उपराष्ट्रपतिः चतुर्थः राष्ट्रपतिः वी गिरी आसीत्। भारत के तीसरे उपराष्ट्रपति तथा चौथे राष्ट्रपति वी गिरी थे। ओडिया भाषा में भारतर तृतीय उपराष्ट्रपति एवं चतुर्थ राष्ट्रपति वी गिरी थिले। द्वितीयं वाक्यम् अस्ति, तस्य जन्म उड़ीसा राज्यस्य ब्रह्मपुर नगरे अभवत्। उनका जन्म उड़ीसा राज्य के ब्रह्मपुर नगर में हुआ था। ओडिया भाषा में तांकर जन्म ओडिशा राज्यर ब्रह्मपुर नगरे होइथिला। तृतीयं वाक्यमस्ति, सः भारत रत्नेन अपि सम्मानितः। उनको भारत रत्न से भी सम्मानित किया गया। ओडिया भाषा में ताकू भारत रत्न द्वारा सम्मानित मध्य करा जाइथिला। चतुर्थं वाक्यमस्ति, सः नैकेषु आंदोलनेषु भागम अभजत। उन्होंने कई आंदोलनों में भाग लिया। ओडिया भाषा में से बहुत आंदोलन रे भाग नेइथिले। सम्यक्, भवते साधुवादाः। प्रियाः श्रोतारः, आगता अस्ति गमनवेला अधुना, किन्तु आगामि सप्ताहे पुनर्मेलिष्यामः इति अस्ति मे वचनम्। तावत्पर्यन्तं भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टि प्रक्रियाम् अस्मभ्यं प्रेषितुं शक्नुवन्ति। अस्माकम् ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। नमो नमः।